पूर्वसङ्कल्पितौ पूर्वोच्चारितगृहगुणगणविशेषेण विशिष्टायां शुभपुण्यसिद्धौ गोत्रः नमोऽहं ममात्मना श्रुती स्मृती प्राणोत्पत्तिप्राप्त्यर्थं प्राप्त्यर्थमप्राप्त्यर्थं प्राप्त्यर्थमुयात् श्रीकालसंरक्षणार्थं च सकलमिति श्रीरामनां स्मृत्यर्थं लोकेशवायां राजद्वारे वा सर्वत्र ईशो विजयलाभादिप्राप्त्यर्थं च मम इह जन्मनि जन्मान्तरे वा कर्तृत्वं शमनार्थं च मम सभार्यस्य सपुत्रस्य बान्धवस्य कुटुम्बस्यातीतस्य समर्थमयादि जरापीडाद्वारा आयुवारोग्ये स्वयादिकृत्यर्थं च परमन्त्रपरतन्त्रपरिवर्तनपद्धत्या योगछेदनाद्वारा गृहेषु शान्तिप्राप्त्यर्थं च श्रीभवानी शङ्कराभ्यां नमः महामृत्युञ्जय देवताभ्यो नमः प्रसन्नताप्राप्त्यर्थं च श्रीमहामृत्युञ्जय देवताभ्यो नमः सम्पूर्णकृपाप्रसादाशीर्वादप्राप्त्यर्थहित अद्य दिवसस्य शुभमेलायान्तर्गतमध्ये रुद्राभिषेककर्मणार्थं च तत् सान्निध्यताप्राप्तिः गुरुपादुकाभ्यां नमः सर्वेभ्यो नमः सान्निध्यताप्राप्त्यर्थ भवानी शङ्कराभ्यां नमः श्रीमहादेवतापरि रुद्राभिषेकदर्शनार्थ तत् श्रीमहामृत्युञ्जयदेवताः प्रसन्नताप्राप्त्यर्थनिमित्त अनेकानेकस्तोत्रपाठद्वारा भगवान् सदा शिवाय नमः प्रसन्नार्थं च तत् गोदुग्धधारया रुद्राभिषेककर्मणा कर्मणार्थं च तत् अद्य दिवसस्य